Rigveda Samhita, the structure of Ṛta. This section highlights the technical architecture of the sacred order known as Ṛta. The cosmic order is presented as an observable regularity in the rising sun, the turning seasons, and the flowing rivers. Varuna and Mitra are the guardians of the structure, watching over oaths and the proper conduct of existence. Brihaspati, the lord of prayer, brings the hidden into manifestation through the power of correct utterance and mantra. Soma is praised within its ritual context, emphasizing its transformation from a plant into a sacred presence through precise preparation. The ritual does not innovate, but perpetuates and honors the unchanging order of the universe. Rigveda ಸಂಹಿತ, ಸವಿತೃದೇವ ಮತ್ತು ಋತದ ಪರಮದರ್ಶನ. ವೈದಿಕ ಚೇತನದ ಪವಿತ್ರ ದೃಷ್ಟಿಯು ಈಗ ಸ್ಪಷ್ಟತೆಯ ಉತ್ತುಂಗಕ್ಕೆ ಏರುತ್ತಿದೆ. ಉಷಸ್ಸಿನ ಸೌಮ್ಯ ಪ್ರಕಾಶದಿಂದ ನಾವೀಗ ಸವಿತೃವಿನ ಪೂರ್ಣ ಪ್ರಜ್ವಲನೆಯತ್ತ ಸಾಗುತ್ತಿದ್ದೇವೆ. ಸವಿತೃ ಎಂದರೆ ದಿವ್ಯ ಪ್ರೇರಕ, ಹಿರಣ್ಯಬಾಹು ಹಾಗೂ ಸಕಲ ಲೋಕಗಳನ್ನು ಚಲನೆಯಲ್ಲಿರಿಸುವ ಮಹಾಶಕ್ತಿ. ಇಲ್ಲಿ ಸ್ತೋತ್ರಗಳು ಬ್ರಹ್ಮಾಂಡದ ಶಾಶ್ವತ ನಿಯಮವಾದ ಋತದ ಕಡೆಗೆ ತಿರುಗುತ್ತವೆ. ಈ ಋತವು ಪ್ರತಿ ಚಲನೆ, ಪ್ರತಿ ಚಿಂತನೆ ಮತ್ತು ಪ್ರತಿ ಸತ್ಯವನ್ನು ಆಳುವ ಪರಮಶಕ್ತಿ. ಇಲ್ಲಿ ಸೂರ್ಯನನ್ನು ಕೇವಲ ಆಕಾಶದ ಒಂದು ಗೋಳವಾಗಿ ಸ್ತುತಿಸದೆ, ಚಲಿಸುವ ಮತ್ತು ನಿಶ್ಚಲವಾಗಿರುವ ಸಮಸ್ತ ಜೀವರಾಶಿಗಳ ಆತ್ಮ ಎಂದು ಆರಾಧಿಸಲಾಗುತ್ತದೆ. ಪ್ರಕಾಶಮಾನವಾದ ಅಶ್ವಗಳಿಂದ ಎಳೆಯಲ್ಪಡುವ ಅವನ ದಿವ್ಯರಥವು ಗ್ರಹಣಿಕೆಯ ಏಕೀಕೃತ ಶಕ್ತಿಗಳನ್ನು ಸಾಗಿಸುತ್ತದೆ. ಹೊರಗಿನ ಸೂರ್ಯನು ಪ್ರಕೃತಿ ಮತ್ತು ಚೇತನ ಎರಡನ್ನೂ ಆಳುವ ಆ ಅಚಲವಾದ ಅಂತರಂಗದ ಸತ್ಯದ ಪ್ರತಿಬಿಂಬವೇ ಆಗಿದ್ದಾನೆ. ಸೌರಶಕ್ತಿಯ ಪಕ್ಕದಲ್ಲಿಯೇ ಪವಿತ್ರ ಜಲರಾಶಿಗಳು, ಅಂದರೆ ಆಪಸ್ ದೇವತೆಗಳು ಪ್ರಕಟವಾಗುತ್ತವೆ. ಇವು ಕೇವಲ ನದಿಗಳಲ್ಲ, ಬದಲಿಗೆ ಸೃಷ್ಟಿಯ ಪ್ರಕಾಶಮಾನವಾದ ಮಾತೃಶಕ್ತಿಗಳು, ಜೀವನದ ಅಮೃತವನ್ನು ಹೊತ್ತೊಯ್ಯುವ ಚೈತನ್ಯದ ಹರಿವುಗಳು. ಸೌರಬಲದೊಂದಿಗೆ ಬೆಸೆದುಕೊಂಡಿರುವ ಈ ಜಲರಾಶಿಗಳು ಒಂದು ಆಳವಾದ ಸಮತೋಲನವನ್ನು ನಮಗೆ ಬೋಧಿಸುತ್ತವೆ. ಸತ್ಯವು ಸೂರ್ಯನಂತೆ ಪ್ರಕಾಶಮಾನವಾಗಿರಬೇಕು, ಜೊತೆಗೆ ನೀರಿನಂತೆ ದ್ರವವಾಗಿಯೂ ಇರಬೇಕು, ಶಕ್ತಿಯುತವಾಗಿರಬೇಕು ಮತ್ತು ಅಷ್ಟೇ ಶುದ್ಧೀಕರಿಸುವಂತಿರಬೇಕು. ಆಧ್ಯಾತ್ಮಿಕ ತಲದಲ್ಲಿ ಈ ಚಲನೆಯು ಸಾಧಕನ ಮಧ್ಯಾಹ್ನದ ಸ್ಪಷ್ಟತೆಯನ್ನು ಗುರುತಿಸುತ್ತದೆ. ಆಂತರಿಕ ಸೂರ್ಯನು ತನ್ನ ಶಿಖರದಲ್ಲಿ ನಿಂತಾಗ ಅಜ್ಞಾನದ ನೆರಳುಗಳು ದೂರವಾಗಿ ಗ್ರಹಣಿಕೆಯು ಸಂಪೂರ್ಣವಾಗುತ್ತದೆ. ಸವಿತೃವು ಈಗ ಸಾಧಕನ ಚಿಂತನೆಯನ್ನು ಋತದ ಹಾದಿಯಲ್ಲಿ ಪ್ರೇರೇಪಿಸುತ್ತಾನೆ. ಸಾಧಕನು ಇನ್ನು ಮುಂದೆ ಬೆಳಕಿಗಾಗಿ ಹಂಬಲಿಸದೆ ಆ ಬೆಳಕಿನಲ್ಲೇ ಲೀನವಾಗಿ ನೆಲೆಗೊಳ್ಳುತ್ತಾನೆ. ಹೀಗೆ ಸಾಧಕನ ಈ ಪವಿತ್ರ ಯಾತ್ರೆಯು ಈಗ ಸೌರರಥದ ಲಯದೊಂದಿಗೆ ಸಾಗುತ್ತಿದೆ. ಜಾಗೃತಗೊಂಡ ಚೇತನವು ತನ್ನ ಅಧಿಕಾರದ ಕೇಂದ್ರಬಿಂದುವನ್ನು ಕಂಡುಕೊಂಡಿದೆ. ಸವಿತೃವಿನೊಂದಿಗೆ ಸಮನ್ವಯಗೊಂಡು ಮತ್ತು ಪವಿತ್ರ ಜಲರಾಶಿಗಳಿಂದ ಪೋಷಿಸಲ್ಪಟ್ಟು ಸಾಧಕನು ನಿಖರತೆ ಮತ್ತು ಕೃಪೆಯೊಂದಿಗೆ ಕಾರ್ಯನಿರ್ವಹಿಸಲು ಕಲಿಯುತ್ತಾನೆ. ಆ ಮೂಲಕ ಬ್ರಹ್ಮಾಂಡದ ಕಾಲಾತೀತ ಆಡಳಿತದಲ್ಲಿ ಜ್ಞಾನಪೂರ್ವಕವಾಗಿ ಭಾಗವಹಿಸುತ್ತಾನೆ. ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. ಪ್ರಭಪಾಂತಂ ರಘುಮನ್ಯವೋಂಧೋ ಯಜ್ಞಂ ರುದ್ರಾಯ ವಿಹೃಷೇ ಭರಧ್ವಂ ದಿವೋ ಅಸ್ತೋಷ್ಯಸೂರಸ್ಯ ವೀರೈರೇಷುಧ್ಯೇವ ಮರುತೋ ರೋದಸ್ಯೋಃ ಪತ್ನೀವ ಪೂರ್ವಹೂತಿಂ ವಾ ವೃಧಧ್ಯಾ ಉಷಾಸಾನಕ್ತಾ ಪುರುಧಾ ವಿದಾನೆ ಸ್ತವೀರ್ನಾಕ್ಕಂ ಜ್ಯೋತಂ ವಸಾನಾ ಸೂರ್ಯಸ್ಯ ಶ್ರಿಯಾ ಸುದೃಶೀಹಿರಣ್ಯೈಃ ಮಮತ್ತು ನಃ ಪರಿಜ್ಞಾವಸರ್ಹಾ ಮಮತ್ತು ವಾತೋ ಅಪಾಂ ಬೃಹನ್ವಾನ್ शीतमिन्द्रापर्वता युवन्नस्तन्नो विश्वे परिवस्यन्तु देवाः उदत्यामे यशसा स्वेदनायैर्यन्तापान्तौ सृजो हुवध्यै प्रभोनपादमपाङ्ग्रेणध्वम् प्रमातरास्मिनस्यायोः आवोर्वन्यमौ सृजो हुवध्यै घोरे वसंसमर्जुनस्य नंसे प्रवः पूष्णे धावना। अच्छा वोचेय वसुधादिमग्नेः। श्रुतम् मे मित्रावरुणाहवे मोदश्रोतम् सदने विश्वतस्यै। श्रोतो न श्रोतोरादिः सुश्रोतः सुक्षेत्रा सिन्धुरद्भिः। स्तुषेतावाम् वरुणमित्ररातिर्गमाम् सदा वृक्षयामेषु वज्रे। श्रुतरथे प्रियरथे दधानाः सद्यः पुष्टिम् निरुन्धानासो अग्मन्। अस्य स्तोषे महीमगस्य राधस्य चासने मनगोणः सुवीराः। जनो यः पद्रेभ्यो वाजिनी बाणश्वावतो रसिनो मह्यम् सूरिः। जनो यो मित्रावरुणावभिदृकपो नवाम् सुरोचक्षयाधृक्। स्वयं स यक्ष्मम् हृदये विधत्त आपयतीम् होत्राभिर्वृता संव्राधतो न कोशोदम् सुदूतः सर्धस्तरो नलाम् भूर्तस्रवाः। विहृष्टरातिर्यातिबाढसृत्वा विश्वासु भृत्सु सरमिच्छूराः। अधग्मन्तानुघोषो हवम् सूरे श्रोता राजानो अमृतस्य मन्द्राः। न भोजभोजन्नीरवस्य राधः प्रशस्तये महिनानथवते। एतम् सर्धम् धामयस्य सूरेरित्यवोचन्दसदयस्य नंसे। युम्नानि येषु वसुताधीरारन् विश्वे सन्वन्तो प्रभृतेषु वाजम्। मन्दामहे दसदयस्य धासेर्यत्पञ्चबिभ्रतो यन्त्यन्ना। किमिष्टाष्टायष्टरस्मिरेतयी सानासस्तरोरविञ्चते नृ। हिरण्यकर्णम् मणिग्रीवमह्नस्तन्नो विश्वे परिपश्यन्तु देवाः। अर्योगिरः सद्य आजग्मुषीरोऽस्राश्चादन्तु भयेष्वस्मे। चत्वारो वामसंसारस्य शिश्वस्त्रयोराज्ञायवसस्य जिष्णोः। रथो वाङ्मित्रावरुणादीर्घात् सास्युमगमस्ति सूरो नाद्यौत्। रथो रथो दक्षिणाया अयोध्यैनम् देवासो अमृतासो अस्तु। कृष्णादुतस्तादर्या आविरायास्तिचित्सन्ति मानुरायक्षयाय। पूर्वा विश्वस्माद्भुवनादबोधिजयन्ति वाजम् बृहति सनुत्री। उच्चाव्यख्यद्युपतिः पुनर्भूरोढागन् प्रथमा पूर्वहूतौ। यदद्य भागम् विभजाधिवृध्यपुषो देवि मत्यत्रासु जाते। देवो नो अत्र सविता नमूना अनागसो वोचति सूर्याय। गृहङ्गृहमहनाजात्यच्छा दिवे दिवे अधिनामा दधाना। शिशासन्ति द्योधनासः सदा गातग्रमग्रमिद्भजते वसूनाम्। भगस्य स्वसा वरुणस्य जामिरुषः सूनृते प्रथमाजरस्व। पश्चासदध्यायो अघस्य धाता जये मतम् दक्षिणजारथेन। उदीरताम् सूनृतावुत्पुरम् धीरुधग्नयः सुजानासो अस्तु। सार्गावसो नितपसापगूढाविष्कृन्वञ्चुषसो विभातीः। अपान्यतेत्यभ्या अन्यते दिविषु रूपे अहनी सञ्चरेते। परीक्षितोस्तमो अन्या गुहा करद्यौ दृशासोऽसु जतारथेन। सदृशीरद्य सदृशीरुजुस्वो दीर्घम् सजन्ते वरुणस्य धाम। अनवद्यास्त्रिंशतम् योजनान्येकैकार्कतुम् परियन्ति सद्यः। जानत्यन्नः प्रथमस्य नाम शुक्रा कृष्णादजनिष्टस्विजीति। ऋतस्य जोषानमीनाभिधामाहरहन्निष्कृतमाचरन्ति। कन्येव तन्वा आसासदानां देहि देवि देवमियक्षमाणम् संस्मयमानाय पतिः पुरस्तादाविर्वक्षांसि कृणुषे विभाति सुसङ्कासा मातृविष्टे भजोषा विस्तन्वम् कृणुषे दृशेकम् भद्रात्तमोषो वितरम् योच्छन दत्ते अन्या उषसो न सन्त अस्मावतीर्गोमातीर्विश्ववारायतमाना रश्मिभिः सूर्यस्य पराचयन्ति पुनराचयन्ति भद्राणामवहमाना उषासाः ऋतस्य रश्मिमानुयच्छमाना भद्रम् भद्रम् कृतोमस्मासु धेहि उषो नो अद्य सुखभाव्योच्छास्मासु राजो मघवत्सु च स्युः। उषा उच्छन्ति समिधाने अग्नाबुद्ध्यन् सूर्यमुर्विया ज्योतिरश्वेत् देवो नो अत्र सवितान्वर्थम् प्रासावीद्धिवत्प्रजदुष्पदित्यै अमीनती देव्यानि व्रतानि प्रमिनती मानुष्या युगानि ईदृशीनामुपमासस्वतीनामायतीनाम् प्रथमोषाव्यद्यौत् एषा दिवो दुहिता प्रत्यदर्शिज्योतिर्वसानासमना पुरस्तात् ऋतस्य पन्थामन्वेति साधु प्रजानति वनदिशो विनाति उपो अदर्शि सन्ध्युवो न वक्षो नोधाजीवाविरकृतप्रियाणि आत्मसन्नस सतो बोधयन्ती तमागात् पुनरेजुषीणाम् पूर्वे अर्धे रजसो अत्यस्य गवाम् जनित्यकृतप्रकेतम् यो प्रथते वितरम् वरीयवो भावनन्ति पित्रोरुपस्था एते देशा पूर्णमादृशेकम् नाजाभिन्नपरिवृणक्ति जामिम् अरेपसा तन्वा आससदानार्भादीषतेन महो विभाति अभ्रादेव पुंसये प्रतीति गत्तारुगीव सनजेधराणाम् जायेव पत्य उशति सुवासा उषाहस्रेव निरीणीते अप्साः स्वस्रेज्यायस्यै योनिमारैरवैत्यस्याः प्रतिचक्ष्येव व्युच्छन्ति रश्मिभिः सूर्यस्याञ्जम् ते समनगाजीभव्राः आसाम् पूर्वासामह सुश्रेणामपरा पूर्वामध्येति पश्चात् प्रत्नवन्नव्यासीर्नो नमस्मे रेवदच्छन्तु सुदिना उषासाः प्रबोधयोषः कृणतो मघोऽन्यबुध्यमानाः पणयः सन्तु रेवदच्छमघवद्भ्यो मघोनिरेवः स्तोत्रे सोऽनृते जारयन्ति अवेयमस्मैर्द्युपतिः पुरस्ताद्युङ्क्ते गवावरुणानामनीकम् नवच्छादसदिप्रकेतुर्गृहम् गृहमुपतिष्ठाते अग्निः उत्ते वयश्चिद्वसतेरभक्तन्नरश्च चेति दुभाजो व्योष्टौ अमासते वहसि भूरि वाममुषो देवि दादुषे मर्त्याय अस्तोर्ध्वं स्तोम्या ब्रह्मणा देवी बृहद्वमुसतीरूषासः युष्माकम् देवीलवसासनेम सहस्रिणम् च सतिनम् च वाजम्। प्रातारत्नम् प्रातरित्वा दधाति तञ्चिकित्वा धत्ते तेन प्रजाम् वर्धयमानायूराजस्पोषेण सचते सुवीराः सुपुरसस्सु हिरण्यस्वस्वो बृहदस्मै वय इन्द्रो दधाति यस्त्वायन्तम् वसूना प्राचरित्वो मुक्षीज एव पतिमुत्सिनाति। आयमद्य सुकृतम् प्रातरिच्छन्निष्टेः पुत्रम् वसुमता रथेन। अंसोः सुतम् पाययमत्सरस्य क्षयद्वीरम् वर्धय सूनृताभिः। उपक्षरन्ति सिन्धवो मयो भुव ईजानम् च यक्ष्यमाणम् च धेनवाः। पृणन्तम् च वपुरिम् च श्रवस्य वो घृतस्य धारा उपयन्ति विश्वताः। नाकस्य पृष्ठे अधितिष्ठति श्रुतो यः पृणाति सह देवेषु गच्छति। तस्मा आपो घृतवर्षन्ति सिन्धवस्तस्मा इयम् दक्षिणा पिन्वते सदा। दक्षिणावतामिदिमानि चित्रा दक्षिणावताम् दिवि सूर्यासः। दक्षिणावन्तो अमृतम् भजन्ते दक्षिणावन्तः प्रतिरन्तः आयुः। मा पृणन्तो दुरीतमेन आरन्नाजारिषः सूरयः सुव्रतासाः। अन्यस्तेषाम् परिधिरस्तु कश्चिदप्रीणन्तमभिसंयन्तु शोकाः। अमन्दास्तोमान् प्रभरे मनीषा सिन्धावधिक्षियतो भाव्यस्य। यो मे सहस्रममीमीत समानदूर्तो राजास्रव इच्छमानः। शतम् राज्ञो नाधमानस्य निष्कान् शतमस्वान् प्रयतान् सद्यादम्। शतम् कक्षीवामसूरस्य गोनाम् दिविस्रभोजनमाददान। उपमास्यावास्वनयेन दत्ता वधूमन्तो दशरथासो अस्तुः। षष्टिः सहस्रमनुगव्यमागात्सनर्कक्षीवाङ् अह्नाम्। चत्वारिंशद्दशरथस्य सोनाः सहस्रस्याग्रे श्रेणिम् नयन्ति। मदच्युतः कृशनावतो अत्यान् कक्षीवन्त उदमृक्षन्त वज्राः। पूर्वावनप्रजातिमाददेवस्त्रीयुक्ता अष्टापरिधाय शोकाः। सुबन्धभोजे विश्याय भव्राणस्वन्तस्रवैरन्त वज्राः। आदधिता परिगधिता जाकाशीके भजङ्गहे। ददादिमह्यम् यादूरीयासूनाम् भोज्या सदा। उपोपमे परावृषमामे दभ्राणि मन्यथाः। सर्वाहमस्मि रोमसा गन्धारीणामिवाभिका। अग्निम् होतारम् मन्येदास्वन्तम् वसुम् सूनुम् सहसो जातवेदसम् विभ्रन्न जातवेदसम्। यर्भूर्भयास्मध्वरो देवो देवाच्या कृपा। घृतस्य बिभ्राष्टिमनोमष्टिशोचिषा जुह्वानस्य सर्पिषाः। यजिष्ठम् त्वा यजमानाहुरेण ज्येष्ठमङ्गीरसाम् विप्रमन्नाभिर्विप्रेभिः सुप्रमन्नाभिः। परिज्मानमिपद्याम् होतारम् जर्षणीनाम्। सोचिष्के संवृषणम् जनिमाविशः प्रावन्तु जूतजे विशाः। स हि पुरोचियोजसा विरुक्मदादीद्यानो भवति द्रुहन्तरः परसन्नद्रोहन्तरः। वेणुजिज्ञस्य समृतौ श्रुवध्वने वयस्थिरम्। निःसहमानो यमतेनाजते धन्वासरानायते। गृहादीतस्मानुदुर्यथा विदेते जिष्टाभिरनिर्दाष्ट्यवसेऽग्नये दाष्ट्यवसे। प्रयः पुरोनिगाहते तक्षद्वनेव शोचिषा। स्थिराजिदन्नानिरीनात्योजसा निस्थिराणि चितोजसा। तमस्य वृक्षमुपरासु धीमहि नक्तं यः सुदर्शतरो दिवादरादप्रायुषे दिवादरात्। आदस्यायुर्ग्रभणवद्वीरुषं मनसूनवे। भक्तमभक्तमभोव्यन्तो अजराः अग्नयोव्यन्तो अजराः। स हि शर्धो न मारुतं तु विश्वनिरप्नस्पतिषूर्मरा स्विष्टनिरार्तना स्विष्टनीः आदद्धव्यान्यादधिर्यज्ञस्य केतुबर्हणा अधस्मास्य हर्षतो हृषीवतो विश्वे जुषन्त पन्थां नरः शुभेन पन्थाम् कीस्तासो अभिद्यवो नमस्यन्त उपवोचन्त भृगवो मथ्नन्तो दासा भृगवः अग्निरेशे वसूनां सुचर्यो धर्मिरेषाम् निषेष्टमेधीरः विश्वासां त्वा विशां पतिं भवामहे सर्वासां समानन्दं पतिं भुजे सत्यगर्वाहसं भुजे अदेशं मानुषाणां पितुर्नयस्यासया अमी च विश्वे अमृता सावयो हव्या देवेष्वावयाः त्वमग्ने सहसा सहं तमः सुष्मिन्तमो जायसे देवतातये रयन्न देवतातये सुष्मिन्तमो हि देवतोऽर्जुम्निन्तमभुतक्रतोः अथ स्माते परिचरन्त्यजरसृष्टिमानो नादर नमो महे सहसा सहस्वतपुनर्बुधे वसुषेणाग्नये स्तोमो बभूत्वग्नये प्रतियदीं भविष्मान् विश्वासुक्षासु जोगुवे अग्रे रेभो न जरदर्षूणां जोर्निर्होतर्षूणाम् स नो नेतिष्ठं ददृशानाभराग्ने देवेभिः सजनासेतुना महोरायः सुचेतुना मही सविष्ठनस्कृति सञ्चक्षे भुजे अस्यै महिस्तोतृभ्यो मघवन् सुवीर्यं मथीरुग्रो न समसा। अजयं जायतमनोषोधरेव लिहोताय ज्येष्ठभुसुजामनुव्रतमग्निस्वमनुव्रतम् विश्वसृष्टिः सखीयते रजिनीव स्रवस्यते अदब्धो होतानिषादजिलस्पदे तरीवीतकिलस्पदे संयज्ञसाधमपि वादयामश्रुतस्य पथा नमसा हविष्मता देवता हविष्मता स न ऊर्जामुपाभृत्यया कृपानजोर्यति यं मातरिस्वामनवे परावतो देवं भाः परावताः एवेन सद्यः पर्येति पार्थिवं मुहुर्गीरेतो वृषभः कणिक्रदद्धद्रेदः कणिक्रदत् सदं चक्षाणो अक्षभिर्देवो वनेषु दुर्वणीः सतो दधानमुपादेषु सानुष्वग्निः परेषु सानुषु स सक्रतुः पुरोहितो दमेदमेऽग्निर्यज्ञस्याध्वरस्य चेतति कृत्वा यज्ञस्य चेतति कृत्वा वेधायेषु यते विश्वा जातानि पस्पसे यतो घृतश्रीगतिधिरजायत वह्निर्वेधा अजायत कृत्वा यदस्य तमेषेषु पृञ्चतेऽग्नेरवेन मरुतान्न भोज्ये शिराय न भोज्या स यष्मादानमिन्वति वसूनाम् च मज्मना सहस्रासते दुरितादभिकृतः संसादघादभिकृताः विश्वो विहाय अरतिर्वसर्दधे हस्ते दक्षिणे धरणिर्नसिस्रथस्रवस्य यानसिस्रथत् विश्वस्मायिति शुध्यते देवत्रा हव्यमोहीषे विश्वस्मायत्सुकृते वारमृण्वत्यग्निर्द्वारा गृह्णपति समानोषे वृजने सन्तमोहितो यज्ञेषु जेन्यो न विस्पतिः प्रियो यज्ञेषु विस्पतिः। स हव्या मानुषाणामिळा कृतानि पत्यते। सहस्रासदे वरुणस्य धूर्तेर्महो देवस्य धूर्तेः। अग्निं होतारमीळते वसुधितिं प्रियं चेदिष्ठमरजन्ये रिरे हव्यवाहन्ये रिरे। विश्वायुं विश्ववेदसं होतारं यजतं कविम्। देवासो रण्वमवसे वसूयवो गीर्भिरण्वं वसूयवाः। यन्त्वं रथमिन्द्रमेधसातये पाकासन्तमिषिरप्रणयसि प्राणवज्जनयसि। सद्यश्चित्तमभीष्टये करो वसश्च वाजिनम्। सास्माकमनवद्यतूतु जानवेधसा मिमां वाचन्न वेधसा। शश्रुधियस्मापृतनासुकासु चिद्दक्षाय्य इन्द्रभराहूतये नृभिरसि प्रदूर्तये नृभिः। यः स्वा अस्तनीतायो विप्रैर्वाजं तरूता। समीशानासयिरथन्त वाजिनं वृक्षमत्यन्न वाजिनम्। दस्मो हिष्मा वृषलं पिन्वसि त्वचं कञ्चिद्यावीररं सूरमत्यं परिवृणक्षिमत्यम्। इन्द्रो तदुभ्यं तद्दिवे तद्रुद्राय स्वयशसे। मित्राय वोचं वरुणाय सप्रथः सुमृळीकाय सप्रथाः। अस्माकं वैन्द्रमुष्मसीष्टये सखायं विश्वायुं प्रासहंयुजं वाजेषु प्रासहंयुजम्। अस्माकं ब्रह्मोदये वा वृत्सुषुकासूचित्। न हि त्वा शत्रुस्तरते शृणोषियं विश्वं शत्रुं शृणोषियम्। निषु नमातिमतिं कयस्य जित्ते जिष्टाभिररणेभिर्नोतिभिरुग्राभिरुग्रोतिभिः। नेषीनो यथा पुराणेनाः सूरमन्यसे। विश्वानि पूरोरपवर्षिवह्निरासावह्न्यन्नो अच्छ। प्रदद्वो जेयं भव्यायेन्द्रवेहव्यो न यजिषवान्मन्मरेजति रक्षोहा मन्मरेजति। स्वयं सो अस्मदानितो वधैरजेतदुर्मतिम्। अवस्रवेदघसं सोपतरमवक्षुद्रमेव स्रवेत्। वनेम तद्धोत्रायाचितन्त्या वनेम रयं राजिवः सुवीर्यं रण्वं सन्तं सुवीर्यम्। दुर्मन्मानं सुमन्तोभिरेमिषावृचीमहि। सत्याभिरिन्द्रं जुम्नहोतिभिर्यत्रं जुम्नहोतिभिः। प्रप्रावो अस्मे स्वयसोभिरूचीपरिवर्ग इन्द्रो दुर्मतीनां धरीमन्दुर्मतीनाम्। स्वयं सारेषयध्येयान उपेशे अत्रैः। हतेव सन्नवक्षति क्षिप्ता जूर्निर्नवक्षति। त्वन्न इन्द्रराजा परीणसा याहि पथा। अनेहसा पुरो याह्य रक्षसा। सचस्वनः पराक आसचस्वास्तमीक आ। वाहिनो दूरादारादभिष्टिभिः सदा बाह्यभिष्टिभिः। त्वन्न इन्द्रराजा तनूषसोग्रं चित्त्वा महिमा चक्षतवसे महे मित्रं नावसे। ओजिष्ठत्रादरवीतारथं कञ्चिदमर्त्य। अन्यमस्मद्रिषेयसञ्चिदद्रिभोरिक्षन्तं चिदद्रिवः। वाहिना इन्द्रदृष्टदस्पृधो वयाता सदमिद्दुर्मतीनाम् देवः सन्दुर्मतीनाम्। हन्ता पापस्य रक्षसस्त्राता विप्रस्य मावतः। अथा हित्वा जनिता जीजनद्वसो रक्षोभणम् त्वा जीजनद्वसो। त्वेन्द्र याह्युपनः परावतो नायमच्छा विदधानीव सत्त्वधिरस्तम् राजेव सत्त्वधिः। हवामहे त्वा भजम् प्रयस्वन्तः सुते सजा पुत्रासो न पितरम् वाजसातयेमम् ज्येष्ठम् वाजसातये विभासोपमिन्द्रसुबाणमद्रिभिः कोशेन सिक्तमबलम् नवंसकस्तादृशानो नवंसकः मदाय हर्यदाय ते दुविष्टमायधायसे आत्वा यच्छन्तु हरितो न सूर्यमहाविश्वे वसूर्यम् अविन्दद्दिवो निहितम् गुहा निधिम् वेर्न गर्भम् परिवेदमस्मन्यनन्ते अन्तरस्मनि व्रजम् वज्रीगवानिवसिषा सन्नङ्गीरस्तमः अपावृणोदिषयन्द्रः परीवृता द्वारयिषः परीवृताः दादृहाणो वज्रमिन्द्रोगवस्योक्षमेव दिग्ममसनाय संस्यादरिहत्याय संस्यादे ज्ञानभोजसाशवोभिन्द्रमज्मना तष्टेव वृक्षम् वलिनो निवृष्टसि परस्वेव निवृष्टसि त्वम् वृथा नद्य इन्द्रसप्तवेच्छा समुद्रमासृजो रथाङ्गिव वाजयतो रथाङ्गिव इतभूतेन युञ्जत समानमर्थमक्षीतम् धेनोरीव मनवे विश्वतोरथो जनाय विश्वतोरथः इमाम् ते वाचम् वसूयन्त आजभो रथम् न धीरस्वपा अदक्षिणः सुम्नाय त्वामादक्षिणुः शुम्भन्तो जेन्यम् यथा वाजेषु विप्रवाजिनम् अत्यनिवसवसे सातये धना विश्वाधनानि सातये भिनत्पुरो नवतिमिन्द्रपूरवेदिवो दासाय मही दासुषे मृतो वज्रेण दासुषे मृतो अतिथिग्वाय संवरम् गिरेरुग्रो अवाभरत् महोधना निरयमानवोजसा विश्वाधनान्योजसा इन्द्रः समत्सु यजमानमार्यम् प्राभद्विश्वेषु सदमोदिमाजिषु स्वर्णेरेष्वाजिषु मनाभेसा सदव्रतार्पणम् कृष्णामारन्धयत् तक्षन्न विश्वम् ददृशानमोषधिन्यर्षसानमोषधि सूरश्चक्रम् प्रबृहज्जातवोजसा प्रभित्ते वाच मरुणो मूषायति शाणामूषायति उशनायत्व रावतो जगन्नूतये कवे सुम्नानि विश्वामनूषेव दुर्वनिरहा विश्वेव दुर्वणीः स नो नव्येभिर्वृढकर्मन्नुक्थैः पुरान्दत्तः पायुभिः पायि शग्मैः विबोधासेभिरिन्द्रस्तमानो वावृधीथाहोभिर्वज्रौः। इन्द्राय द्योरसूरो अनम् मदेन्द्राय मही पृथिवी परीमभिर्जुम्नसातापरीमभिः इन्द्रम् विश्वे सजोषसो देवासो दधिरे पुरः इन्द्राय विश्वासमनानि मानुषा रातानि सन्तु मानुषा विश्वे गृहीत्वा समनेषु तुञ्जते समानमेकम् वृषमन्यपप्रथक्स्वस्वनिष्यपपृथक् तन्त्वानाभन्नपर्षणिम् शूरस्य दुरिधीमहि इन्द्रम् न यज्ञैस्त्रिजयन्त आजवस्तोमेभिरिन्द्रमाजवाः धित्वा ततस्वे मिथुनावस्यमो व्रजस्य सातागव्यस्य निःसृजः सक्षन्त इन्द्र निःसृजाः यद्गव्यन्ताद्वाजना स्वा अर्यन्ता समूहसि आविष्करिक्रद्वृषणम् स चाभुवम् वज्रमिन्द्र स चाभुवम्। विदुष्टे अस्य वीर्यस्य पूरभः पुरो यदिन्द्रसारधीरवादीरः सासहानो अवादीरः साधस्तमिन्द्रमत्यमयध्युं सवसस्पते। महीमामुष्णाः पृथिवी इमा अपो मन्दसान इमा अपः आदित्ये अस्य वीर्यस्य जर्किरन्मदेषु वृषन्नुषिजो यथावीत सखीयतो यथावीत चकर्थकालमेभ्यः पृतनासु प्रवन्तवे। ते अन्यामन्याम् नद्यम् सनिष्णतश्रवस्यन्तः सनिष्णत उतो नो अस्या उषसो जुषेदह्या अर्कस्य बोधि अभिषो हवीमभिस्वर्षादाहवीमभिः यदिन्द्रहन्तभे मृधो वृषा वज्रञ्चिकेदसि आमे अस्य वेदसो नवीयसो मन्वश्रुधिनवीयसः मन्तमिन्द्रवावृधानो अस्मयुरमित्रयन्तम् दुविजातमर्त्यम् वज्रेण सूरमर्त्यम् यदि यो नो अघायति शृणुष्व सुश्रवस्तमः दृष्टन्नयामन्नपभूतदुर्मतिर्विश्वापभूतदुर्मतिः। त्वया वयम् मघवन्वोर्वेधन इन्द्रत्वोदाः साधक्यामवृतम् यतो वा निजामभनुष्यतः नेदिष्ठे अस्मिन्नहन्यधीमोचानसुन्वते अस्मिन् यज्ञे विचाये मा भरे कृतम् वा जयन्तो भरे कृतम् स्वर्गेषे भर आप्रस्य वग्मन्युषर्बुधस्वस्मिन्नञ्जसि क्राणस्य स्वस्मिन्नञ्जसि अरन्निन्द्रो यथा विदेशीष्णाशीष्णोपवाच्याः अस्मत्रादे सध्यक्सन्तु रातयो भद्रा भद्रस्य रातयाः तत्तु प्रयः प्रत्नथा देशि यस्मिन् यज्ञे वारमकृण्वदक्षय मृतस्य वारशिक्षयम् इदन्वो चेरधद्विदान्तः पश्यन्ति रश्मिभिः सघाविदे अन्विन्द्रो गवेषणो बन्धुक्षिभ्यो गवेषणः नो यदिच्छादे पूर्वथान प्रवाच्यम् यदङ्गीरोभ्यो वृणो नपव्रजमिन्द्रशिक्षन्नपव्रजम् ऐभ्यः समान्यादिशास्मभ्यम् जेषियोत्सीज सुन्वद्भ्यो रन्धया कञ्चीनव्रतम् ऋणायन्तम् जिनव्रतम् संयज्ञनाम् कृतोभिः सूरयेक्षयद्धने हिते तरुणन्दस्रवस्य वः प्रयक्षन्दस्रवस्य वाः तस्मा आयुः प्रजापतिर्बाधे अर्चन्योजसा इन्द्रभोक्यम् दिधिषन्दधीतयो देवानधीतयाः इमम् तमिन्द्रापर्वता पुरोयुधायो नः प्रधन्यातपदन्तमिद्धतम् वज्रेण तन्तमिद्धतम् दूरे कर्ता यच्छन् सद्गहनम् यदि नक्षत् अस्माकम् शत्रून् परिशूरविश्वतो धर्मादर्शेष्टविश्वताः। उभे पूना विरोधसि ऋतेन द्रुहो दहाभिसंमहीरनिन्द्राः अभिव्रज्य यत्र हता अमित्रा वैलस्थानम् परिदृढा असेरन् अभिव्रज्याजितद्रिवः शीर्षाया तुमतीना छिन्दिवडूरिणा पदा महावडूरिणा पदा अवासाम् मघवञ्जहि शब्दो यातुमतीनाम् वैलस्थानके अर्मके महावैलस्थे अर्मके यासाम् तिस्रः पञ्चाशतोऽभिर्नङ्गैरपावपः। तत्सुते मनायति तकत्सुते मनायति। विसङ्गवृट्यमम् भृणम् पिशाचीमिन्द्रसंवृण सर्वम् रक्षो निबर्हय। अवर्मह इन्द्रदादिः सुधीरः भीषाम् अद्रिवो घृणान्न भीषाम् अद्रिवः। सुष्मिन्दमोहि सुष्मिभिर्वधैरुग्रेभीयसे। अपूरुषघ्नो प्रतीतसूरसत्त्वभिस्त्रिसप्तैः सूरसत्त्वभिः मनोधीसुमनम् क्षयम् परेण दस्वन्भानो हिष्माय जत्यवद्विषो देवानामवद्विषाः। सुन्वानयित्सीषा सति सहस्रा भाग्यवृतः। सुन्वानायेन्द्रो ददात्याभुवम् मयिम् ददात्याभुवम्। आत्वाजुवोरहणाभिप्रयो वाजो वहन्तिह पूर्ववीतये सोमस्य पूर्ववीतये। ऊर्ध्वा ते अनुसूनृता मनस्तिष्ठतु जानती। नियुत्वा दारथेनायाहि धावने वायो मखस्य धावने। वन्दन् कृत्वा मन्दिनो वाजलिन्दवोऽस्मत्क्राणासः सुकृता अभिद्यवो गोभिक्राणा अभिद्यवः। यद्धक्राणायिरध्यै रक्षं सुगन्धभूतयाः। सध्रीजीना नियुतो धावने धिय उपब्रुवत ईन्धियाः। वायुर्यं ते रोहिता वायुररुणा वायुरथे अजिरा धुरिवोढवे वयिष्ठा धुरिवोढवे। प्रबोधया पुरन्धिं जार आस सतीमिव। प्रदक्षय रोदसी वासयोरसस्रवसे वासयोषसाः। तुभ्यामुषासः सुजायः परावती भद्रावस्त्रादन्वते तंसु रश्मिषु चित्रानव्येषु रश्मिषु। तुभ्यम् धेनुः स भर्दुघा विश्वावसूनिरोहते। अजनयो मरुतो भक्षणाभ्यो दिव आभक्षणाभ्यः। तुभ्यम् शुक्रासः शुचायस्तुरण्यभो मदेषूग्रायीषणन्तभुर्वण्यपामीषन्तभुर्वणि। माम् शारीरसमानो भगमीट्टेतः कवीये। त्वम् विश्वस्माद्भुवनात्पासि धर्मणा सूर्यात्पासि धर्मणा। त्वम् नो वायवे रामपूर्व्यः सोमानाम् प्रथमः पीतिमर्हसि सुतानाम् पीतिमर्हसि। उतो विहृत्मादीनाम् दिशाम् बभर्जुषीणाम्। विश्वायुक्ते धेनवो दुह्र आशिरम् घृतम् दुह्रत आशिरम्। शीर्णम् बर्हिरुपनो याहि भीतये सहस्रेण नियुता नियुत्वते सतनीभिर्नियुत्वते। तुभ्यम् हि पूर्ववीतये देवा देवाय ये विरे। ऋते सुतासो मधुमन्तो अस्थिरन्मदाय क्रत्वे अस्थिरन्। तुभ्यायम् सोमः परिभूतो अद्रिभिस्पार्हावसानः परिकोशमर्षति शुक्रावसानो अर्षति। तवायम् भाग आयुषु सोमो देवेषु हूयते। महावायो नियुतो याह्यस्मयुर्जुषाणो याह्यस्मयुः। आनो नियुद्भिः शतिनीभिरध्वरम् सहस्रिणीभिरुपयाहि वीतये वायो हव्यानि वीतये। तवायम् भागऋग्वियः सरस्विः सूर्ये सदा। अध्वर्यभिर्भरमाणा अयम् सदवायो शुक्रायम् सदा। आवाम् रथो नियुत्वान् वक्षतवासेभिप्रयाम् सुसुधीतानि वीतये वायो हव्यानि वीतये। पिबतम् मध्वो अन्धसः पूर्वमेयम् हिमाम् हितम्। वाजवाचन्द्रेण राधसागतमिन्द्रश्च राधसागतम्। आभाम् धियो ववृत्युरध्वरा उपेममिन्द्रम् वर्मृजन्त वाजिनमाशुमद्यन्न वाजिनम्। तेषाम् विपदमस्मयू आनो गन्धमिहोत्या। इन्द्रवायो सुतानामद्रिभिर्युवम् मदाय वाजदायुवम्। इमे माम् सोमा अप्स्वासुतायुगाध्वर्युभिर्भरमाना अयम् सतवायो शुक्रायम् सदा। एते मामभ्यसृक्षदतिरः पवित्रमासवाः। युवायवोधिरोमान्यव्यजा सोमासो अत्यव्यजा। अतीवायो ससतो यायतो यत्र ग्राभावदति तत्र गच्छतम् गृहमिन्द्रश्च गच्छतम्। विसोनृतादृशेरीयते घृतमा पूर्णया नियुता याथो अध्वरमिन्द्रश्च याथो अध्वरम्। अत्राहतत्त्वहेते मध्वाहूतिम् यमस्वत्थमुपतिष्ठन् दयायवोऽस्मे ते सन्तु जायवाः। साकम् गावः सुपदे पच्यते जपो न ते वायमुपदस्यन्ति धेनवो नापदस्यन्ति धेनवाः। इमे ये ते सुवायो बाह्वोजसोऽन्तर्नदीते पतयन्त्युक्षणो महिव्राधन्त भुक्षणाः। धन्वम् चिद्ये अनासवो धीराश्चिदकीरौकसः। सूर्यस्येव रश्मयो दुर्नियन्तवो हस्तयोर्दुर्नियन्तवः। प्रसज्येष्ठम् विचिराभ्याम् बृहन्नमो हव्यम् मतिम् भरतामृळयद्भ्याम् स्वादिष्ठम् मृळयद्भ्याम्। सम्राजा घृतासूती यज्ञे यज्ञमुपस्तुता। अथैनोः क्षत्रम् न कुतश्च नाधृषे देवत्वम् नूचिदाधृषे। अदर्शि गातुरुरवेवरीयसी मन्था ऋतस्य समयम् सरश्मिभिश्चक्षुर्भगस्य रश्मिभिः। वृक्षम् मित्रस्य दादानमर्यम् नो वरुणस्य च। अथा दधाते बृहदुक्त्या अम्बज उपस्तुत्यम् बृहद्वयाः। ज्योतिष्मतीमदीतिम् धारयक्षीतम् स्वर्वतीमास चेते दिवे दिवे जागृवाम् सा दिवे दिवे। ज्योतिष्मक्षत्रमासाते आदित्यादानुनस्पती। मित्रस्तयोर्वरुणो यातयज्जनोर्यमायातयज्जनः। अयम् मित्राय वरुणाय सन्तामः सोमो भूत्वभवानेष्वाभगो देवो देवेष्वाभगः। तम् देवासो जुषेरत विश्वे अद्य सजोषसः। तथा राजानागरथो यदीमहर्ता वाना यदीमहे। यो मित्राय वरुणायाविधज्जनो नर्वाणम् तम् परिपातो अम्रासो दास्वाम् संवर्तमम् घाता। समर्यमाभिरक्षत्यजोयन्तमनुभ्रतम् उक्थैर्येनोः परिभूषदिव्रतम् स्तोमैराभूषदिव्रतम्। नमो दिवे बृहति रोदसीभ्याम् मित्राय वोचम् वरुणाय मीरुषे वीराय मीरुषे। इन्द्रमग्निमुपस्तुहि ज्योक्षमर्यमनम् भगम्। ज्योग्जीवन्तः प्रजया सचेमहि सोमस्योती सचेमहि। ऊती देवानाम् वयमिन्द्रवन्तो मंसीमहि स्वयशसो मरुद्भिः। अग्निर्मित्रो वरुणः शर्मयम् सन्तनस्याम भगवानो वयम् च। सुषुमाजातमद्रिभिर्गोश्रीदामत्सरा इमे सोमा सोमत्सरा इमे आराजानादिविस्पृशास्मत्रागन्तमुपानः इमे राम् मित्रावरुणागवासिरः सोमा शुक्रागवासिरः इम आयातमिन्दवः सोमा सोदध्यासिरः सुता सोदध्यासिरः उत वा मुषसो बुधि साकम् सूर्यस्य रश्मिभिः सुतो मित्राय वरुणाय पीतये चारुहृदाय पीतये ताम् वाम् धेनुम् न वा सरीमंसम् दुहन्त्यद्रिभिः सोमम् दुहन्त्यद्रिभिः अस्मत्रागन्तमुपनोर्वाञ्च सोमपीतये अयम् वाम् मित्रावरुणानृभिः सुतः सोमापीतये सुतः। प्रप्रापूष्णस्तु विजातस्य सस्यते महित्वमस्य तपसो न सन्तते स्तोत्रमस्य न सन्तते अर्चामि सुम्नयन्नहमन्त्योतिमयो भुवम् विश्वस्य यो मन आयुजुवे मखो देव आयुजुवे मखः प्रहित्वा पूर्णन्नजिरम् नयामाधिस्तोमेभिः कृण्वरणमोजसा वृथपुष्टो न पीपरो वृथाः भुवे यत्त्वामयो भुवम् देवम् सख्यायमर्त्याः अस्माकमाङ्गूढाम् जुम्निनस्कृधि वाजेषु जुम्निनस्कृधि यस्य ते पूषन् सख्ये विपन्यवः क्रत्वा चित्सन्तो वसा बुभुज्रिर इति क्रत्वा बुभुज्रिरे तामनुत्वा नवीयसीम् नियुतम् राजयीमहे अहेलमानपुरुषम् ससरी भव वाजे वाजे सरी भव अस्य भूषणमुपसातये भुवो हेलमानो ररिवा अजास्वश्रवस्य कामजास्व कोषुत्वा ववृधीमहि स्तोमेभिर्दस्म साधुभिः नयित्वा भूषण्णतिमन्य आघृणेन ते सख्यमबन्धुमे। अस्तु श्रौषट्पुरो अग्निम् धिया दधानुदच्छब्दो दिव्यम् व्रीणीमह इन्द्रवायु व्रीणीमहे यद्धक्राणाविवस्वादिनाभासन्दायिनव्याधि अध प्रसूनमुपायन्तु धीतयो देवान्नच्छानधीतयाः यद्धत्यन्मित्रावरुणावृता दध्या ददासे अनृतम् स्वेन मन्युना दक्षस्य स्वेन मन्युना युवोरित्ताधिसद्मस्वपश्यामहिरण्यम् दीभिश्च नमनसा स्वेभिरक्षभिः सोमस्य स्वेभिरक्षभिः इमाम् स्तोमेभिर्देवयन्तो अश्विना श्रावयन्त इव श्लोकभाजवो युवाम् भव्याभ्या आयवाः युवोर्विश्वा अधिश्रियः प्रक्षश्च विश्ववेदसा वृषायन्ते माम् अभयो हिरण्यये रथे दस्रा हिरण्यये अचेदिदस्राव्यो नागावृण्वतो युञ्जते वाम् रथयुजो दिविष्टिष्वध्वस्मानो दिविष्टिषु अधीवाम् सामबन्धुरे रथे दस्रा हिरण्यये पथे वयन्तावनुशासतारजाञ्जसासासतारजाः सजीभिर्नः सजीवसूदिभानक्तम् दशस्यतम् मावाम् रातिरुपदसत्कदाचनास्मद्रातिः कदाचन। वृषन्निन्द्र वृषभानास इन्दव इमे सुता अद्रिषुदास उद्भिदस्तुभ्यम् सुदास उद्भिदाः। ते त्वा मन्दन्तु दावने महे चित्राय राधसे। गेर्भिर्गिर्वाहस्तवमान आगहि सुमृळीको न आगहि। ओषु नो अग्ने शृणुहि देवेभ्यो ब्रवसि यज्ञियेभ्यो राजभ्यो यज्ञियेभ्यः। यद्धत्यामङ्गीरोभ्यो धेनुम् देवा अदत्तन। विदाम् दुह्रे अर्यमा कर्तरी सचा एषताम् वेद मे सचा। मोषु वो अस्मद्विदानि स्यासना भुवन् जुम्नानि मोदजारिषुरस्मत्पुरोदजारिषुः। यद्वश्चित्रम् युगे युगे नव्यम् घोषादमत्यम्। अस्मासु तन्मारुतो यच्च दुष्टरम् दुधृता यच्च दुष्टरम्। तज्जह्न मे जनुषम् पूर्वो अङ्गीराः प्रियमेधः कण्वो अद्रिर्मनर्विदुस्ते मे पूर्वे मनुर्विदुः। तेषाम् देवेष्वाजतिरस्माकम् तेषु लाभजः। तेषाम् पदेन मह्यान मे गिरेन्द्राग्नि आन मे गिरा। होता यक्षद्बलिनो मन्तवार्यम् बृहस्पतिर्यजति वेन वृक्षभिः पुरुवारेभिरुक्षभिः। जगर्भा दूरादिशम् श्लोकमद्रेण धत्मना। अधारयतरनिन्दानि सुक्रतुः पुरुषत्मानि सुक्रतुः। ये देवासो दिव्येकादशस्थ पृथिव्यामध्येकादशस्थ। अप्सुक्षितो महिनैकादशस्थ ते देवासो यज्ञमिमञ्जूरध्वम्। वेदिषजे प्रयतामायसुद्युते दासमेव प्रभरायोनिमग्नये। वस्त्रेणेव वासयामन्मनाशुचिम् ज्योतिरथम् शुक्रवर्णम् तमोहनम्। अभिद्विजन्मातृभृतन्न वृज्यते संवत्सरे वा वृधे गद्धमी पुनः। अन्यस्यासा जिह्वयाजेऽन्योऽन्येन बलिनो वृष्टवारणः। कृष्णप्रदौ वेभिरे अस्य सक्षिता उभातारेते अभिमातराशिषुम्। राजाजिह्वम् धसजनन्दम् दृषच्युतमासाच्यम् कृपजम् वर्धनम् विदुः। मुक्षो कोमलमे मानवस्य तेन रुद्रवः कृष्णसीतासभूजुवाः। असमनाधिरासो रघुष्यतो वातजूता उपयुज्यन्त आसवाः। आदस्य ते ध्वसयन्तो वृथेरते कृकलाभाम्महिवर्पः करिक्रतः। यत्सीम् महीमवनिम् प्राभिमन्वेदविश्वसंस्तनयन्नेति नानदत्। भूषण्णयोधिमभ्रूषणम् न ते वृषे भवत्रीरभ्येति रोरूपत्। भोजायमानस्तन्वश्च शुम्भते भीमो न शृङ्गादविधावधृग्भिः। स संस्थिरो विष्टिरः सङ्गृभायति जानन्नेव जानकीर्नित्यासाये। पुनर्वर्धन्ते अपीयन्ति देव्यामन्यद्दर्पः पित्रो कृण्वते सजा। समग्रवः केशिने सङ्गिरे ऊर्ध्वास्तस्तर्मम् ऋषे प्रायवे पुनः। तासाम् जलाम् प्रामुञ्जन्ये दिनानाददसंवरम् जनयन् जीवमस्तृतम्। अधीवासम् परिमातो रिहन्नाभिः सत्त्वभिर्याधिविद्रयाः। पयोदधत्पद्मतेरेरेहस्रदानुष्येनी सजते वत्तनीरः। अस्माकमग्ने मघवत्सु देविह्यदस्सु सीवान्वृषभोदमूनाः। अपास्या शिशुमतीरदीतेर्वर्मेव युत्सु परिजर्भूराणः। इदमग्ने सुधीतम् दुर्धीतादधि प्रियादो चिन्वन्नः प्रेयो अस्तु ते। यत्ते शुक्रम् तन्वो रोचते सुचितेनास्मभ्यम् मनसे रत्नमात्मम् तथा जनावमुदनो गृहाय नित्यारित्राम् पद्मतीम् रास्यग्ने। अस्माकम् वीराम् मघो नो जनाश्चया पारया चर्मया च अभीनो अग्न उक्थविद्यो गुर्याद्या भाक्षामा सिन्धवश्च स्वोताः। यव्यम् यव्यम् यन्तो दीर्घाहेषम् वरमरण्यो वरन्त। बलित्तादद्वपूषेधायिदर्शनम् देवस्य वर्गस्सह सोऽयथो जनि। यदीमुपः परते साधते मतिर्कृतस्य धेना अनयन्त सश्रुताः। वृक्षोपपुः पितुमान्नित्यासयेद्विलीयमा सप्तसीवासु मातृषु। तृतीयमस्य वृषभस्य दोहसे दश प्रमतिम् जनयन्त योषणः। निर्यतीम् बुध्नान्महिषस्य वर्पसयीशानासस्सवसाक्रन्तसूनयाः। यदीमनुप्रदिवो मध्वा आधमे गुहासन्तम् मातरिष्वामथायति। प्रयत्पितुः परमान्नीयते पर्यावृक्षुधो वीरुधो दंसुरोहति। उभायदस्य जनुषम् यदिन्वदादित्यविष्ठो अभवद्घृणा शुचिः। आजन्माद्रेरावि सद्या स्वासु चिरहिंस्यमानमुर्विया विवाभृते। अनुयत्पूर्वारुवत्सनादिबोधिनव्यासीष्वरासु धावते। आदिद्धोतारम् वृणते दिविष्टिषु भरामिव पप्रजानास ऋञ्जते। देवान्यत्कृत्वा वर्त्मना पुरुष्टतोमर्तम् संसम् विश्वधावेति धायसे। यदस्थाद्यजतो वाता ज्योतितो ह्वानो न वक्त्वा जनना अनाकृतः। तस्य पद्मम् दक्षुषः कृष्णजम् हसस्तुति जन्मनो रजः न जातः शिक्वाभिकृतोऽद्यामङ्गेभिररुणेभिरीयते। आदस्य ते कृष्णासो दक्षिसूरयः सूरस्येव त्वेषथाधीषते भयाः। भयाह्यग्ने वरुणो धृतव्रतो मित्रस्या सद्रे अर्यमा सुदानवः। यत्सेवनुक्रतूना विश्वथा विभुररान्नमेमिः परिभूरजायथाः। त्वमग्ने समानाय सुन्वते रत्नम् यविष्ठदेवतानिन्वसि। तन्वारुणव्यम् सहसो युवम् भजम् भगन्नकारे माहिरत्नधीमहि। अस्मे रयन्नस्वर्थन्तमो न सम्भगम् दक्षन्नपावृतासि धर्णसिम्। रश्मीम् क्रीभयोजमधिजन्मानि उभे देवानाम् संसमृता च सुक्रतुः। उदनः श्रुत्योत्मा जीरास्वहोता मन्द्रश्रेणवच्चन्द्ररथः। सनानेरन्नेरतमेरमोरोऽग्निर्वामम् सुविकम्बस्यो अच्छ। अस्ताव्यग्निः साम्राज्याय प्रतरम् दधानः। अमी च ये मघवानो वयम् च मिहन्तसूरो अधिनिष्ठतन्यो। समिद्धो अग्नावह देवा अद्ययतश्रुचे। तन्तुम् तनुष्वभूर्यम् सुतसो मायदाशुषे। धृतवन्तमुपमासि मधुमन्तम् तनूनपात्। यज्ञम् विप्रस्य मावतस्य समानस्य दासुषाः। शुचिः पावको अद्भुतो मध्वा यज्ञम् मिमिक्षति। न रासंसस्त्रिणा दिवो देवो देवेषु यज्ञियाः। ईरितो अग्नामहेन्द्रम् चित्रमिह प्रियम्। इयम् हित्वा मजन्ममाच्छा सुजिह्ववच्यते। स्नानासो यतश्रुतो बर्हिर्यज्ञे स्वध्वरे। ऋञ्जे देव्यजस्तममिन्द्राय शर्म सप्रथाः। विश्रायन्तामृतावृतः प्रजै देवेभ्यो महीः। पापगाधः पुरस्पृहो द्वारो देवीरसश्चताः। आबन्धमाने उपाकेन क्तोषासा सुपेशसा। यज्ञीऋतस्य मातरासीदताम् बर्हिरासुमत्। मन्द्रजिह्वाजुगुर्वणिहोरारादेव्या कवी। यज्ञम् नो यक्षतामिमम् सिद्धमद्यति विस्पृशम्। सुधिर्देवेष्वत्पीता होत्रा मरुत्सु भारती। इला सरस्वती महीधर्यस्सीदन्तु यज्ञियाः। तन्नस्तुरेवमद्भूतम् पुरुवारम् पुरुत्मना। तष्टापोषाय विश्वतु राजेनाभानो अस्मयोः। अवसृजन्नु पद्मना देवान्यक्षिपनस्पते। अग्निर्हव्याशुषूदति देवो देवेषु मेधीरः। भूषण्वते मरुत्वते विश्वदेवाय वायवे। स्वाहा गायत्रवे पदे हव्यमिन्द्राय कर्तन। स्वाहा कृतान्या गह्युपहव्यानि वीतये। इन्द्रागाहि श्रुधीहवम् माम् भवन्ते अध्वरे। प्रतव्यसीम् नव्यसीम् भीतिमग्रये वाचो मतिम् प्रसः सूनवे भरे। भवान्नपाद्यो वसुभिः सह प्रियो होता पृथिव्याम् यशीदृप्रियाः। स जायमानः परमे व्योमन्याविरग्निरभवन्मातरिश्वने। अस्य क्रत्वा समिधानस्य मध्वना प्रत्यावासोजिः पृथिवी आरोचयत्। अस्य त्वेषा अजरा अस्य भानवस्तु सन्दृशः सुप्रतीकस्य सुद्युताः। भात्वक्षसो अत्यक्तम् न सिन्धवोऽग्नेरेजन्ते अससन्तो अजराः। यमे ऋणे भृगवो विश्ववेदसंनाभा पृथिव्या भुवनस्य पद्मना। अग्निरङ्गीर्भिर्हीनुहि स्वादमेजये कोपस्वो वरुणो न राजति। न यो वराय मरुतामिव स्वरस्येनेव सृष्टा दिव्या यथासनीः। अग्निर्जम्भैस्तिगिरैरत्यभर्वति योधो न सत्रान् सवनान् विरिञ्जते। कुविन्नो अग्निरुचथस्य वीरसद्वसुष्कुविद्वसुभिः काममावरत्। चोदः कुवित्तो दुर्यात् साधयेधियः सुजिप्रतीकम् तमया धिया गृणे। घृतप्रतीकम् वरदस्य धूर्षुरमग्निम् मित्रम् न सामिधानरञ्जते। इन्धारो अक्रो विदधे हृदेत्यच्छुक्रवन्नामधूनायम् सतेधियम्। अप्रायुच्छन्नप्रायुच्छद्भिरग्ने शिवेभिन्नः पायिभिः पायि सक्मैः। अदब्धेभिरद्रेभितेभिरिष्टेनेभिरद्भिः परिपाहि नोजाः। ये दिप्रहोदा व्रतमस्य माययोध्वाम् दधानः शुचीपेशसन्धियम्। अभिसृजः क्रमदे दक्षिणावृतो या अस्य धाम प्रथमम् हनिंसते। अभिमृतस्य दोहना अनूषतयोनौ देवस्य सदने परीवृताः। अपामुपस्थे विभृतो यथा वासदधस्वधा आदयत्या विरीयते। योषदस्य वयसा तदिद्वपुः समानमर्थम् वितरिक्रतामितः। आदीम् भगो न हव्यः समस्मदा वोढुर्न रश्मीन् समयम् स्तदारथिः। यमीम् त्वा समयसा सपर्यतः समाने यो नामिथुना समोकसा। दिवाननक्तम् बलितो युवाजनि पुरोचरन् नजरो मानुषायुगा। तमीम् हिन्वन्ति धीतयो दशदृशो देवम् मत्वा सभूतये हवामहे। धनोरधिप्रमद आसन्नत्यभिवृदद्भिर्वयुनानबाधिक। त्वम् यज्ञे दिव्यस्य राजासि त्वम् पार्थिवस्य पशुपाजीवत्मना। बृहतीयभिश्रिया हिरण्यजीवक्परी बर्हिरासाते। अग्ने जुरस्वप्रतिहर्यतद्वचो मन्द्रस्वधा भरतजातसुक्रतो। यो विश्वतः प्रत्यङ्गसी दर्शतो रण्वः सन्दृष्टो विधुमाक्षयाः। संवृच्छता स जगामासवेदसति कित्वा ईयते सान्वीयते। तस्मिन् सन्धि प्रसिडस्तस्मिन् निष्ठयः समाजस्य समानः सुष्मिनस्पतिः। पवित्रच्छन्ति न शिवो विपृच्छति सेनेव धीरो मनसा यदग्रभीत्। न मृष्यते प्रथमम् नापरम् वचोऽस्य क्रत्वा सजते अप्रदृढितः। तविद्गच्छन्ति जुह्वा हस्तमर्वतीर्विश्वान्येकशृणभद्वतांसि मे। गुरुप्रैरस्ततो निर्यज्ञसाधनोच्छिद्रोदिर्यजुरादत्तसम्रभाः। उपस्थायम् चलति यत्समारसद्यो दातस्तत्सारयुज्येभिः। अविश्रान्तम् वेदतेनान्त्ये मुदेयदीम् गच्छन् युसतीराभिष्ठितम्। शरीम् मृगो अप्योपनर्गुरुपत्वस्योपमस्याम् निधायि। यब्रवीद्वयुनामर्त्येभ्योऽग्निर्विद्वान् मूर्धानम् सप्तरश्मिम् गृह्णीषेणो नमग्निम् पित्रोरुपस्थे। षट्तमस्य चरतो ध्रुवस्य विश्वा दिवो रोचनापप्रिवांसम्। उक्षामहाभिवक्षये अजरस्थस्थापितभूतिर्विश्वः। उर्व्याः पदो निदधाति सानौ रिहन्त्यूधो अरुषासो अस्य। समानम् वत्समभिसञ्चरन्ति विश्वग्धेनो विचरतः सुमेके। अनपवृज्याम् मध्वनो विमाने विश्वान् केताम् अधिमहो दधाने। धीरासः पदम् कवयो नयन्ति नानाहृदा रक्षमाणा दुर्गम्। शिशासन्तः पर्यपश्यन्त सिन्धो माविरेभ्यो अभवत्सूर्यो नृन्। दृक्षेण्यः परिकाष्ठा सुजेन्य ईरेण्यो महो अर्भाय जीवसे। वृत्राजदभवत्सूरहेभ्यो गर्भेभ्यो मघवा विश्वदर्शतः। तथा ते अग्ने सुजयम् रायोर्ददासुर्वाजेभिरासुषाणाः। उभे यत्तोकेतनजेतधानारतस्याम् प्रणयन्त देवाः। बोधा मे अस्य वचसो जविष्ठमम् निष्ठस्य प्रभृतस्य स्वधामः। ईयदित्वो अनुत्वो गृणादिवन्दारुस्ते तन्वम् वन्दे अग्ने। ये वायवो मामते यन्ते अग्ने पश्यन्तो अन्धम् दूरिरादरक्षन्। रक्षताम् सुकृतो विश्ववेदादित्सन्तयद्रिपवो नागदेभुः। यो नो अग्ने अररिवाङ्गघायुररातीवा वर्चयति द्वयेन मन्द्रो गुरुः पुनरस्तु सो अस्मानुमक्रीष्टधर्मम् दुरुक्तैः उत वायः सहस्य प्रविद्वान् मर्तो मर्तम् वर्चयति द्वयेन। अतः पायिस्तवमानस्तुवन्तमग्ने वाकिम् नो दुरिताय धायीः। मसीद्यदीम् विष्टो मातरिस्वाहोतारम् विश्वाप्सम् विश्वदेव्यम् निरन्तधर्मदृश्यासु भिक्षुस्वा अर्णचित्रम् वपुषे विभावम् ददानविन्नदातभन्तवन्माग्निर्वरूसम्मतस्य चाकन् जुषन्त विश्वान्यस्य कर्मोपस्तुतिम् भरमानस्य कारोः नित्ये चिन्नुयम् सदने जगृभ्रे प्रशस्तिभिर्दधिरे यज्ञियासः प्रसूनायन्त कृभयन्त यष्टावश्वासो न रथ्योरारहाणाः पुरूणि दस्मो निरीनादिजम्भैराद्रोचते वन आविभावा आदस्य वासो अनुवादि सोतिरस्तुर्न सर्यामसनामधुद्यून् नयम् विपभो नरेषण्यभो गर्भे सन्तम् रेषणारेषयन्ति अन्धा पश्यानदभन्नभिक्षा नित्या सजीम् प्रेतारो अरक्षन्। महस्स राजयेष ते पथिर्धन्निनजिनस्य वसूनः पद आ उपद्रजम् तमद्रजो विधन्नित् स यो मृडा नराम् नरोदस्योऽस्रवोभिरस्ति जीवबीजसर्गः प्रजस्रस्रानश्रीतयो नौ आयः पुरम् नार्मि नेमदीदेदत्यः कविर्न भन्यो नार्वा सूरो नरुरुक्वाम् छदात्मा अभिद्विजन्मातृरोचनानि विश्वारजांसि सुजानो अस्तात् होतायुष्ठो अपां सधस्थे अयम् स होतायोर्द्विजन्मा विश्वादधे वार्याणि श्रवस्या मर्तो यो अस्मै सुदुको ददास पुरुत्वा दास्वान्वोचेरिरग्ने तपस्विता रोदस्येव शरणामहस्य व्याधिनस्य धनिनः प्रहोषे चितरारुषः कदाचन प्रजिगतो अदेवयोः स चन्द्रो विप्रमर्त्यो महो व्राधम् तमो दिवि प्रप्रेत्ते अग्ने वनुषस्याम मित्रम् नयम् सिंयागोषु गव्यवस्वाध्यो विदधे अप्सुजीजनन् अरे जेताम् रोदसीपाजसा गिरात् प्रतिप्रियम् जनुषामवाह यद्धद्यद्वाहम् पुरुमीलस्य सोमिनः प्रमित्रासो न दधिरे स्वाभुवाः अधक्रतुम् विदतम् गातुमर्चतभुतश्रुतम् वृषणापस्यावतः आवाहम् भूषान् क्षिरयो जन्मरोदस्य प्रवाच्यम् वृषणादक्षसे महे यदि मृता जभगतो यदर्वते प्रोत्र यासिम्यावीतो अध्वरम् प्रसाक्षिरसुरजामहि प्रजर्तावानामृतमाघोषतो बृहत् युवम् दिवो बृहतो दक्षमाभुवम् कान्नधुर्युपयुञ्जाते अमः मही अत्र महिना वारमृण्वतो रेण वस्तुज आसद्मन् धेनवाः स्वरन्दितावूपरताजसूर्यमानिमृतगुणसस्तक्ववीरीव आमृताय केशिनीरनूषतमित्रयत्र वरुणघातुमर्चतः अभत्मना सृजतम् पिन्वतम् धियो युवम् विप्रस्य मन्मनाभिरज्यतः यो वाम् यज्ञैः। समानो हतासति कविर्होता जगति मन्मसाधनः। उपाहरम् गच्छतो बीजो अध्वरमच्छागिरस्सुमतिम् गन्तमस्मयू। युवाम् यज्ञैः प्रथमा गोभीरञ्जतरुतावानामनसो न प्रयुक्तिषु। मन्मना संयता गिरो दृप्यता मनसा रेवता साथे। रेवद्वयो ददाथे रेवता साथे नरा मायाभिरितभूतिमाहीनम्। न वान्द्यावोहभिर्नोत सिन्धवो न देवत्वम् पनयो नानसुर्मघम्। युवम् वस्त्राणि पीवसावसाथे युवोरच्छिद्रामन्तवोह सर्गाः। अवातिरतमृतानि विश्वऋतेन मित्रावरुणासु चेथे। एतश्च नत्वो विचिकेतदेषाम् सत्यो मन्त्रः कविशस्तर्घावान्। शिरस्सिंहन्ति चतुरश्रिरुग्रो देवरिलोह प्रथमाजूर्यन्। अपादेति प्रथमा पद्वतीनाम् कस्तद्वाहम् मित्रावरुणाचीकेत। गर्भो भारम् भरत्याचीदस्य ऋतम् विभक्त्यनृतम् नितारीर्। प्रयन्तमित्परिजारम् कनीनाम् पश्यामसि नोपनिपद्यमानम्। अनवप्रज्ञापिततावसानम् प्रियम् मित्रस्य वरुणस्य धाम। अनस्वो जातो अनभीषुरर्वाकनिक्रदत्वदयदूर्ध्वसानुः। अचितम् ब्रह्मजुषुर्युवानः प्रमित्रे धाम वरुणे गृणन्ताः। आधेनवो मामतेजमवन्तीर्ब्रह्मप्रियम् पीपजन् स्वस्मिन्नूधन्। विद्वोभिक्षेत वयुनानि विद्वानासा विवासन्नदीतिमुरुष्येत्। आवाम् मित्रावरुणा हव्यजुष्टिम् नमसा देवावपसाववृत्याम्। अस्माकम् ब्रह्मपृतनासु दह्या अस्माकम् वृष्टिर्दिव्यासु पारा। महसजोषाः हव्येभिर्मित्रावरुणानहोभिः। घृतैर्घृतस्नो अधयद्वामस्मे अध्वर्यवो न धीतिभिर्भरन्ति। प्रस्तुतिर्वान्धामनप्रयुक्तिरयामि मित्रावरुणासु वृत्तिः। हिनक्ति यद्वाम् विदधे होता सुम्नम् वाम् सूर्यवृषणाभिलक्षणम्। दीपाय धेनुरदीतर्वृताय जनाय मित्रावरुणाः विर्दे। हिनोति यद्वाम् विदधे समर्यम् स रातहम् व्योमानुषो न होता। उत वाम् भिक्षुमध्यास्वन्धो गावापश्च पीपयन्त देवीः। उतो नो अस्य पूर्व्यः प्रतिर्दम् गीतम् पातम् प्रयास उस्रियायाः। कृष्णार्णवम् वीर्याणि प्रवोचम् यः पार्थिवानि विभमे रजांसि। यो अस्कभाजदुत्तरम् सधस्थम् विचक्रमाणस्त्रेधोरुगायः। प्रदत्कृष्णस्तवते वीर्येण मृगो न भीमः कूचरो गिरिष्ठाः। यस्योरुषु त्रिषु विक्रमणेष्वधिक्षियन्ति भुवनानि विश्वा। प्रविष्णवे सूषमे तुमन्वगिरीक्षिता गुरुगायाय वृष्णे। यजिरम् दीर्घम् प्रजातम् सधस्थमेको विममे त्रिभिरुत्पदेभिः। यस्य त्रिपूर्णामधूना पदान्यक्षीयमाना स्वधया वदन्ति। यवत्रिधातु पृथिवीमुदद्यामेको दाधारभुवनानि विश्वा। तदस्य प्रियमभिपाथो अस्याम् नरो यत्र देवयवो वदन्ति। गुरुक्रमस्य हि बन्धुरिच्छा विष्णोः पदे परमे मध्वमुत्साह। ताभाम् वास्तोऽन्यस्मसिकमध्ये यत्र गावो भूरि शृङ्गा अयासाः। अत्राहतदूरुगायस्य वृष्णः परमम् पदमवभाति भूरि। प्रभःपान्तमन्धसोऽधियाजते महे सूराय विष्णवेदार्चत। यासानूनि पर्वतानामदाभ्यामहस्तस्थदुरर्वदेव साधुना। एषमित्था समरणम् सिमीवतोरिन्द्राः विष्णो सुतपावामुरुष्यति। यामर्त्याय प्रतिधीयमानमित्कृशानोरस्तु रसनामुरुष्यथाः। आयीम् वर्धन्ति मह्यस्य पुंस्यम् मातरा नयति रेतसे भुजे। दधातिपुत्रो वरम् परम् पितुर्नाम तृतीयमधिरोचने दिवः। तत्तदितस्य पुंस्यम् गृणीमसीनस्य त्रातुरऋणस्य मीरुषाः। यः पार्थिवानि त्रिभिरुद्विगामभिरुक्रमिष्टोरुगायाय जीवसे। वेदितस्य क्रमणे स्वदृशो भिक्षायमत्यो भुरण्यति। तृतीयमस्य न किरात दर्शति वयश्च न पतयन्तः पतत्रिणाः। चतुर्भिः साकम् न बलिम् च नामभिश्चक्रम् न वृत्तम् यदीन्द्रवीर्वत्। बृहच्छरीरो विविमानऋक्वभिर्युवा कुमारप्रत्येत्याहवम्। भवा मित्रो न सेव्यो घृतासु तिर्विभूतद्युम्नये भजाभू सप्रथाः। अधा ते विष्णो विदुषा चिदध्यस्तोमो यज्ञश्च हविष्मता। यः पूर्व्याय वेधसे नवीयसे सुमध्यानये विष्णवेददासति। यो जातमस्य महतो महिप्रवत्से दुःस्रवो भिर्युज्यम् चिदभ्यासत्। तमुस्तोतारः पूर्व्यम् यथा वितरितस्य गर्भम् जनुषा विवर्तन। आस्य जानन्तो नाम चिद्विवर्तनमहस्ते विष्णो सुमतिम् भजामहे। तमस्य राजावरुणस्तमस्विना कृतम् सचन्तमारुतस्य वेधसाः। राधारदक्षमुत्तममहर्विदम् व्रजम् च विष्णस्य जीवापोर्नुते। आयो विवाय सचथाः जदैव्यरिन्द्राय विष्णः सुकृते सुकृत्तरः। मेधाः जन्मत्रिगधस्तार्यमृतस्य भागे यजमानमाभजत्। अभोज्यग्निर्मौदेति सूर्यो व्यूषाश्चन्द्रामह्या वो अर्चिषा। आयुक्षातमस्विना जात वेरथम् रासावीद्देवः सविता जगत्पृथक्। यद्युञ्जाते वृषणमश्विना रथम् घृतेन नो मधुना क्षत्रमुक्षतनम्। अस्माकम् ब्रह्मवृतनासु जिन्वतम् भजम् धनासूरसाता भजेमहि। अर्वाङ्क्रीचक्रो मधुवाह नो रथो जीरास्वो अश्विनोर्यातु सुष्टूतः। बन्धुरो मघवा विश्वसौभगः चतुष्पदे। आनवोर्जम् वहतमश्विना युवम् मधुमत्यानः कसजामि मिक्षतम्। राजस्तानिष्टम् नीरवांसि वृक्षतम् सेनातन्वेनो भवतम् स चाभुवा। युवम् गगर्भम् जगदीर्धत्सो युवम् विश्वेषु भुवनेष्वन्तः। युवमग्निम् च वृषणापवश्च वनस्पतीङ्ग्रश्विना वैराजेथा। युवम् हस्तो भिषजा भेषजेभिरसो हस्तो रथ्या आराच्येभिः। अतो क्षत्रमधिधत्तमुग्रायो माम् गमिष्मान् मनसा ददास।